ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितप्रकरणे भवामः। तद्धितप्रकरणस्यापि तत्र अपत्याधिकारप्रकरणं वयं पठन्तः स्मः। अस्मिन् अपत्याधिकारप्रकरणे तत्र गतपाठे अस्माभिः आदिवृद्धिः या वर्तते सा अन्त्यवृद्धेः अर्थात् अचोन्यणिति इत्यस्य सूत्रस्य, अपि च उपधावृद्धेः अर्थात् अतोपधायाः इत्यस्य सूत्रस्य च बाधिका भवति आदिवृद्धिः। आदिवृद्धिः नाम तद्धितेषु चामादयः किति च इति। तत्र प्रामाण्यं दृष्टं, कश्चन न्यायः लौकिकः अपि तत्र आश्रितः। प्रामाण्यं शास्त्रोक्तं प्रामाण्यं तु तत्र पुष्करसद इति शब्दस्य पाठः तत्र अनुशतिकादिगणे कृतः। सः पाठः एव तत्र ज्ञापकः भवति अस्मिन् सिद्धान्ते। ततश्च तक्रकौण्डिन्यन्यायविषये अपि काचित् चर्चा तत्र कृता। तदनन्तरं तस्यापत्यम् इति सूत्रं कुतः आरब्धं वर्तते इति कश्चन विचारः तत्र श्लोकवार्तिकेन कृतः। श्लोकवार्तिकञ्च अस्माभिः तस्येदम् इत्यपत्येपि बाधनार्थं कृतं भवेत्, उत्सर्गः शेष एवासौ वृद्धान्यस्य प्रयोजनम् इति श्लोकवार्तिकमादाय विचारः आरब्धः वर्तते। नाम तस्येदम् इत्यनेन विधीयते यः अण्, तम् अणं प्रबाध्य तस्य अपवादः छ प्रत्ययः प्रवर्तते। तस्यापि बाधनार्थं तस्यापत्यम् इत्यस्य सूत्रस्य पृथक् सूत्रस्य अपेक्षा वर्तते। तत्सूत्रं सूत्रकारेण कृतम् इति। पुनश्च तत्र आक्षिप्तं यत् वृद्धाच्छः इति यत् सूत्रं वर्तते तत्सूत्रं तु शेषाधिकारे अन्तर्भवति। तत्र च अपत्यादि चतुरर्थ्यन्तेभ्यः एव अन्यः यः भवति सः शेषत्वेन परिगण्यते। नाम अपत्यार्थः तत्र नान्तर्भवति इति। तथा च यः नाम अपत्यार्थः यः वर्तते, अपत्यार्थस्य शेषाधिकारे तु अन्तर्भावः एव नास्ति। अतः छप्रत्ययस्य प्रसक्तिरपि न भवति, एवं खलु। अतः तद्बाधनार्थं नाम छप्रत्ययस्य बाधनार्थं तस्यापत्यम् इति सूत्रं कर्तव्यम् इति कुतः। अतः तत्र स्पष्टीकरणं कुर्वता अग्रिमश्लोकस्य तृतीयचरणे उक्तम् उत्सर्गः शेषः एव असौ इति। नाम तत्र अपत्यार्थः यः वर्तते सः शेषः एव वर्तते, तदेव अत्र प्रतिपाद्यमानं वर्तते। तदेव च अस्माभिः इतः अग्रे प्रतिपादनीयं वर्तते। तत्र च आदौ उत्सर्गलक्षणम् अपि उक्तवान् व्याख्याता। नाम उत्सृज्यते अदन्तबाह्वादिप्रकृतिभ्यः वियुज्यते इति उत्सर्गः। कर्मणि च तत्र घञ् प्रत्ययः भवति। उत्सर्गलक्षणम् उक्त्वा तर्हि अपत्यार्थः अपि तत्र शेषे अन्तर्भवति इति तत्र प्रतिपाद्यते। ततः तस्य प्रतिपादनपूर्वकम् इदानीम् अस्माभिः अग्रे पठनीयं वर्तते। एतावता च अस्माभिः तत्र तद्धितप्रकरणस्य एषः सप्तमः पाठः गतपाठः पठितः। अधुना अग्रिमः पाठः अष्टमः पाठः अपत्याधिकारप्रकरणस्य अस्य आरब्धः भवति। तत्र अस्माभिः अग्रे किम् उच्यमानं वर्तते व्याख्यात्र
तत्र अवधानं कर्तव्यं। कथयति तदेव गतपाठस्य अन्ते अस्माभिः यः उत्सर्गलक्षणं पठितं ततः परम् अधुना उच्यमानं वर्तते। अदन्तबाह्वादिभिन्नप्रकृतिसम्बद्धः अपत्यार्थः असौ शेषः भवत्येव इत्यर्थः। पूर्वं तत्र अयं खलु पक्षः उत्थापितः, नाम अपत्यादिचतुर्थ्यन्तेभ्यः यः अन्यः सः शेषः भवति। एवं किल, अपत्यार्थः अपि च देशः, तत्र कालः, अपि च अदूरभवश्च तेन निर्वृत्तम् इत्यादयः ये अर्थाः, तेभ्यः एतेभ्यः एते पञ्च अर्थाः उक्ताः सन्ति। कुतः? शेष इति अधिकारात् पूर्वमेव इमे पञ्चापि अर्थाः उक्ताः वर्तन्ते। तर्हि तत्र अपत्यार्थोऽपि अन्तर्भवत्येव खलु, वा न वा? तत्र पञ्चसु अर्थेषु मया एकः अपत्यार्थः उक्तः किल, अन्ये अर्थाः तत्र तदेव देशार्थः भवति, कालार्थः अत्र न भवति। मया किञ्चित् कालार्थः इत्युक्तः खलु, सः न। अपत्यार्थः, देशार्थः, निवासार्थः, निर्वृत्तार्थः, अदूरभवार्थश्च। अस्तु, एवं तर्हि तेषु नाम शेषे अपत्यार्थः तु नान्तर्भवति, अतः वृद्धाच्छः इति च शेषे वर्तते। अतः कथं वृद्धाच्छः इति तत्र नाम तस्येदम् इत्यस्य अपवादत्वेन उपस्थातुं शक्नोति। यदि तस्येदम् इत्यनेन तत्र इदम् इति शब्देन अपत्यार्थस्यापि ग्रहणं क्रियेत, तर्हि तस्य अपवादः, तस्येदम् इत्यस्य अपवादस्तु तत्र वृद्धाच्छः इति अस्ति एव। एवं खलु, यतः इदं तस्येदम् इत्यपि वस्तुतः तत्र शेषाधिकारे एव अन्तर्भवति खलु, एवं किल। यतः शेषाधिकारः कुतः आरब्धः इति गतपाठे उक्तमेव। चतुर्थाध्यायस्य द्वितीयपादस्य 92तमं सूत्रं भवति। तत्रैव अग्रे गत्वा 14,100तमं सूत्रं वृद्धाच्छः इति भवति, एवं किल। तस्येदम् इत्यपि 20,100तमं सूत्रं वर्तते तृतीयपादस्य, अतः शेषाधिकारे अन्तर्भावः अस्ति एव, एवं किल। तर्हि शेषाधिकारे विद्यमानयोः तस्येदम् अपि च तस्य अपवादस्य वृद्धाच्छः इत्यस्य अनयोः अपत्यार्थे प्रवृत्तिरेव नास्ति। तर्हि कथं वृद्धाच्छः इत्यस्य बाधनाय तस्यापत्यम् इति सूत्रं कृतम् इति उच्यते भवता इति पूर्वपक्षिणा उच्यते, एवं किल। तत्रैव स्पष्टीकरणं क्रियमाणम् अस्ति। एषा पङ्क्तिः अतीव अवधानेन अवगन्तव्या। अत्रैव समाधानं वर्तते। किम्? अदन्तबाह्वादि व्याख्याने कथयन्नस्मि। अदन्तबाह्वादिप्रकृतिभिन्न किम् अदन्तबाह्वादिभिन्नप्रकृतिसम्बद्धः अपत्यार्थः शेषः, अपत्यार्थः असौ शेषः भवत्येव इत्यर्थः। नाम शेषे इत्यतः पूर्वम् अपत्यार्थे प्रत्ययाः भवन्ति, परन्तु कीदृशाभिः प्रकृतिभिः, तत्र कीदृक् प्रकृतिभिः सः अपत्यार्थे प्रत्ययः भवति इति चेत् अदन्तप्रकृतिभिः, अपि च बाह्वादिगणे पठिताः ये शब्दाः वर्तन्ते तैः च तेभ्यश्च। अदन्तप्रकृतिः कुतः ज्ञायते? अत इति मया उक्तमेव। बाह्वादयः प्रकृतयः कुतः गृह्यन्ते इति चेत् बाह्वादिभ्यश्च इति सूत्रमेव साक्षात् वर्तते खलु।
अतः तस्मात् शेषे इत्यतः पूर्वम् अदन्तप्रकृतीनां नाम अदन्ताः ये सन्ति ये शब्दाः तेभ्यः, अपि च बाह्वादिगणे पठिताः सन्ति ये शब्दाः तेभ्यः अपत्यार्थे तत्र प्रत्ययाः उक्ताः वर्तन्ते। किं तावत्यः एव प्रकृतयः वर्तन्ते वा? अदन्ताः अपि च बाह्वादिगणे पठिताः, किं ततः भिन्नाः प्रकृतयः एव न सन्ति वा इति चेत् न, ततः भिन्नाः अपि प्रकृतयः वर्तन्ते एव। अतः ततः भिन्नाः याः प्रकृतयः वर्तन्ते, याः प्रकृतयः नाम मूलशब्दाः, ये शब्दाः अदन्तत्वं न भजन्ते, ये च शब्दाः बाह्वादिगणे नान्तर्भवन्ति, तेभ्यः अवशिष्टाः ये शब्दाः, तेभ्यः के अवशिष्टाः इति तु अचिरेण ज्ञास्यते। तेभ्यः अवशिष्टाः ये शब्दाः तेषां तु शेषे अन्तर्भावः कर्तव्यः एव। अतः शेषे अन्तर्भावः यदि भवति तर्हि तैः सह अपत्यार्थोऽपि सम्बद्धः भवत्येव, एवं खलु? तदेव अत्र उच्यमानं वर्तते। नाम अदन्तबाह्वादिभिन्नप्रकृतिसम्बद्धः अपत्यार्थः असौ, नाम एषः यः अपत्यार्थः वर्तते सः शेषः भवत्येव इति। नाम सः शेषे तस्य अन्तर्भावः भवत्येव। आम्, यदि तु नाम अपत्यार्थसम्बद्धाः सर्वाः अपि प्रकृतयः अथवा अपत्यार्थसम्बद्धाः तत्र नाम येभ्यः अपत्यार्थे प्रत्ययः विधातव्यः वर्तते, ते सर्वेपि शब्दाः यदि शेषे इति अधिकारात् पूर्वमेव पठिताः अभविष्यन् तर्हि तु वयं वक्तुं शक्नुमः स्म यत् इदानीं शेषे इत्यतः अग्रे अपत्यार्थः नान्तर्भवति इति, एवं खलु? एषः उत्सर्गः अपत्यार्थः यः वर्तते सः शेषाधिकारे नान्तर्भवति, परन्तु तथा नास्ति। यतः शेषे इत्यतः पूर्वं तु अदन्तबाह्वादि तत्र प्रकृतिभ्यः एव अपत्यार्थे प्रत्ययः विहितः। अत्र किमुच्यमानं वर्तते? अदन्तबाह्वादिभिन्नप्रकृतिसम्बद्धः अपत्यार्थः शेषः भवति एव इति। इति अभिप्रायः वर्तते कस्य तत्र श्लोकवार्तिकस्य तृतीयस्य चरणस्य, किम् उत्सर्गः शेषः एव असौ इति। समीचीनम्, अस्तु। तर्हि अस्यां पङ्क्तौ विशिष्य चिन्तनं कर्तव्यं वर्तते। अस्याः पङ्क्तेः स्पष्टतायाः परम् अग्रे के विचाराः क्रियमाणाः वर्तन्ते ते स्पष्टतां यास्यन्ति। अग्रे कथयति, आक्षेप्तुः हि नाम येन आक्षेपः कृतः वर्तते, कः आक्षेपः कृतः वर्तते? तस्यापत्यम् अत इत्येकसूत्रम् अभिमतं, नाम एकमेव सूत्रं कुर्वन्तु इति, खलु? अत इत्येतदर्थं तस्यापत्यमिति अपेक्षितं, तर्हि तत्र एकमेव सूत्रं भवतु, तस्यापत्यम् पृथक्तया सूत्रारम्भस्य का अपेक्षा, एवं खलु? तर्हि पृथक्तया सूत्रस्य अपेक्षा सैव वर्तते, का? नाम तदेव तस्येदमित्यस्य अपवादः वृद्धाच्छः इति, छ इत्यस्यापि बाधनाय तत्र तस्यापत्यम् इति पृथक् सूत्रम् अपेक्षितम्। अन्यथा अस्तु एकेनैव सूत्रेण सिद्ध्यति स्म, अङ्गीकुर्मः, परन्तु तस्य अपेक्षा वर्तते एव। तर्हि कथयति अत्र, आक्षेप्तुः हि तस्यापत्यम् अतः इति एकसूत्रम् अभिमितं। समीचीनम्। एकमेव यदि सूत्रं कृतं तर्हि तु तत्र वृद्धाच्छः इत्यस्य बाधः तेन न स्यात्। तर्हि विशेषेण अत इत्यनेन एव सम्बन्धः तस्य स्यात्, अधिकाधिकं बाह्वादिभ्यश्च इत्यत्र वा तस्य अनुवर्तनं वयं स्वीकर्तुं शक्नुयाम। अतः छ प्रत्ययस्य बाधनार्थं तदेव प्रथमे पादे यदुक्तं तस्य पत्यं तस्येदमित्यपत्ये विबाधनार्थं कृतं भवेत् इति अपत्येपि तस्येदमित्यस्य अपवादः यः छ प्रत्ययः प्राप्तः तस्यापि बाधनार्थं तस्यापत्यम् इति पृथक् सूत्रं कर्तव्यम् इत्यर्थः। समीचीनम्।
अस्मिन् विचारे सूक्ष्मा काचित् दृष्टिः अपेक्षिता। यद्यपि क्लेशो नास्ति, अवधानेन चिन्तने कृते सति प्रविशति बुद्धौ। अस्तु, अग्रे गच्छामः। अग्रे किं कथयति व्याख्याता? विनियुक्तात् अन्यः शेषः, नाम यः विनियुक्तः तस्मात् यः अवशिष्टः सः खलु शेषः। तर्हि कः नाम तदेव पूर्वं यः सिद्धान्तः उक्तः, शेषे नाम अपत्यार्थस्य शेषे अन्तर्भावाय तस्यैव अत्र नाम विस्तरेण व्याख्यानम् अथवा सरलतया इतोपि व्याख्यानं कुर्वन्नस्ति। विनियुक्तात् अन्यः शेषः, नाम यः विनियुक्तः, शेषे इत्यतः पूर्वम् अपत्यार्थः अदन्तबाह्वादिप्रकृतिभ्यः विनियुक्तः, एवं खलु? तदेव अग्रे कथयति, अदन्तबाह्वादिप्रकृतिसंयुक्त अपत्यार्थः एव विनियुक्तः वर्तते, एवं खलु? अग्रे कथयति, न तु तद्भिन्नप्रकृतिसंयुक्तापत्यार्थोऽपि, एवं खलु? नाम अदन्तभिन्नः बाह्वादिप्रकृतिभिन्नश्च यः अपत्यार्थः वर्तते सः न विनियुक्तः वर्तते। कस्मात् पूर्वं? शेष इत्यस्मात् पूर्वं, शेषे इति अधिकारात् पूर्वम्। अतः अदन्तप्रकृतिभिन्नः बाह्वादिप्रकृतिभिन्नश्च यः भिन्नेभ्यश्च विहितः यः अपत्यार्थे प्रत्ययः अथवा यः अपत्यार्थः सः तु इतोपि अवशिष्टः वर्तते एव। अतः तस्य शेषे इत्यस्मिन् अन्तर्भावः कर्तव्यः इति भवत्येव इति कथयति। ततश्च तस्य शेषत्वात्, नाम सः अवशिष्टः यः किम् प्रकृतिसम्बद्धः यः अपत्यार्थः वर्तते, एवं खलु? तस्य शेषत्वात् तस्मिन् अपत्ये छस्य प्रसक्तत्वात्, एवं खलु? नाम छ इति तत्र प्रसक्तः भवति। तद्बाधनार्थं तस्यापत्यम् इति पृथक् सूत्रं कर्तव्यम् एव भोः इति आक्षेप्त्रा यः आक्षेपः आरब्धः आसीत् तस्य कृते इदम् उत्तरम् अत्र दत्तम्। समीचीनम्। अग्रे कथयति, सति चास्मिन् पृथक् सूत्रे, नाम इदं यत् पृथक् सूत्रं खलु क्रियते, अग्रे उच्यते प्रकृतिसामान्यसंयुक्त अपत्यार्थस्य, अत्र किञ्चित् तत्र पाठभेदः वर्तते। तत्र मम पुस्तके सम्पादकः कथयति, अत्र एवं पङ्क्तिः आरब्धा वर्तते खलु, सति चास्मिन् पृथक् सूत्रे, तदनन्तरं किमुक्तं, प्रकृतिसामान्यसंयुक्त, यद्यपि एवमपि समन्वयनं भवति, परन्तु अत्र इतोपि पाठः दृश्यते। सः पाठः कथं दृश्यते इति चेत् अदन्तबाह्वादिप्रकृतिसामान्य, नाम अत्र अदन्तबाह्वादि इत्यपि वर्तते, ततः परम् अत्र प्रकृतिसामान्य इति उच्यते इत्यर्थः। अतः तत्र तदेव नाम अत्र यदि वयं सरलतया एतां पङ्क्तिम् इतोपि अवगन्तुम् इच्छामः तर्हि तत्र अदन्तबाह्वादि इत्यपि अस्यां पङ्क्तौ योजयन्तु। अतः अहम् एतं पाठमेव, नाम पाठभेदः यः दृश्यते तं पाठभेदं पुरस्कृत्य एव अत्र योजयिष्यामि। समीचीनम्। अस्तु। तर्हि किमित्युच्यते, तथा सति पृथक् सूत्रे अदन्तबाह्वादिप्रकृतिसामान्य संयुक्त अपत्यार्थस्य, समीचीनम्, उपयुक्तत्वात्, नाम सः तु उपयुक्तः वर्तते एव, उपयुक्तत्वात् अशेषत्वात् छस्य न प्राप्तिः, नाम छ इत्यस्य प्राप्तिः न भवति इति अप्राप्तिसम्पादनद्वारा, नाम तस्य छ इति प्राप्तेः अप्राप्तेः सम्पादनद्वारा छबाधकत्वं तस्यापत्यं छबाधकत्वं तस्यापत्यम् इति पृथक् सूत्रस्य सिद्धम् इति। नाम पङ्क्तेः अभिप्रायः एषः एव वर्तते, नाम छ प्रत्ययः वर्तते, सः शेषाधिकारे वर्तते, तत्र तु तस्यापत्यम् इत्यस्य अन्तर्भावः न भवति, अन्तर्भावः न भवति इति कृत्वा
छ प्रत्ययस्य बाधनाय तस्यापत्यम् इति सूत्रं नारब्धव्यम् इति यद् उच्यते तथा नास्ति वस्तुतः। अत्र तु यः नाम तस्यापत्यम् इत्यतः पूर्वं याभ्यः प्रकृतिभ्यः तत्र छ प्रत्ययः उक्तः, तद्भिन्नाः याः प्रकृतयः अवशिष्टाः तत्सम्बद्धश्च यः अपत्यार्थः सः शेषपदार्थे अन्तर्भवत्येव। तस्य अन्तर्भावः शेषपदार्थे भवत्येव। अतः तत्र यः छ प्रत्ययः प्राप्तः भवति तस्य छ प्रत्ययस्य बाधनाय तत्र तस्यापत्यम् इति तत्र सूत्रम् अपेक्षितम् एव इति अभिप्रायः। अत्र पङ्क्तेः समन्वयनम् इत्थं कर्तव्यम्। अग्रे उच्यते अयम् अप्राप्तबाधः इत्युच्यते। अप्राप्तबाधः एषः वर्तते, प्राप्तः नासीत्, एषः बाधः प्राप्तः नासीत्, नाम अप्राप्तः एषः बाधः। परन्तु अप्राप्तोऽपि बाधः अत्र युक्त्या प्रतिपाद्यते। सा च युक्तिः एषा एव, नाम तथा नास्ति भोः, शेषे इत्यत्रापि अपत्यार्थः अन्तर्भवत्येव। अतः तस्य तत्र तस्येदम् इत्यस्य अपवादः यः छ प्रत्ययः उपस्थितः भवति तस्यापि बाधनाय तस्यापत्यम् इति सूत्रम् अपेक्षितम् एव। यद्यपि अङ्गीकुर्मः तत्र इदम् इत्यनेन अपत्यार्थः अपि अपत्यम् इत्यपि तत्र गृहीतुं शक्यते तस्येदं, परन्तु तस्य अपवादः छ प्रत्ययः। छ प्रत्ययस्यापि अपवादाय अथवा बाधाय तस्यापत्यमिति सूत्रम् अपेक्षितमेव। समीचीनम्। अग्रे कथयति ननु एवमपि उपगोः अपत्यम् इत्यत्र उपगोः अवृद्धत्वात् छस्य नैव प्रसक्तिः किं पृथक् सूत्रेण इत्यतः आह। नाम तत्र उपगु इति शब्दः वर्तते खलु, सः शब्दः तत्र नाम तत्र अदन्तप्रकृतिकः नास्ति, अकारान्तः नास्ति, किञ्च बाह्वादिगणे अपि एषः उपगुशब्दः नास्ति, एवं किल। अतः नाम उदाहरणाय एकम् उदाहरणं, तत्र एकं निदर्शनं स्वीक्रियमाणं वर्तते। उपगु इति एव इति शब्दः खलु इदानीम् अदन्तबाह्वादिभिन्नप्रकृतिकः एकः भवितुम् अर्हति। कुतः? अकारान्तता तस्य नास्ति। अपि च कुतः? बाह्वादिगणे एषः उपगु इति शब्दः न पठितः, एवं किल। अतः तदेव उच्यते नन्वेवमपि उपगोः अपत्यम् इत्यत्र उपगोः अवृद्धत्वात्, नाम तस्य वृद्धसंज्ञा नास्ति। कथं वृद्धसंज्ञा तस्य वक्तुं शक्यते? वृद्धिर्यस्य चामादिस्तद्वृद्धम् इति खलु उच्यते। अतः उपगोः अवृद्धत्वात् छस्य नैव प्रसक्तिः, छ प्रत्ययस्य प्रसक्तिः न भवति खलु, यतः वृद्धा छः इत्यनेन खलु उच्यते। तस्य वृद्धसंज्ञा खलु अपेक्षिता। वृद्धसंज्ञा यदि अपेक्षिता तर्हि उपगु इति शब्दस्य आदिः यः अच् तेन वृद्धिसंज्ञकेन भाव्यं खलु। उ इत्यस्य तु वृद्धिसंज्ञा न भवति। कुतः? वृद्धिरादैच् इति अनुशासनात्। आ ऐ औ एषामेव वृद्धिसंज्ञा भवति। उ इत्यस्य तु वृद्धिसंज्ञा नास्ति। अतः वृद्धिसंज्ञा अत्र आद्यस्य अचः नास्ति यदि, तर्हि उपगु इति शब्दस्य वृद्धसंज्ञा अपि न भवति, एवं खलु। यतः वृद्धसंज्ञा वृद्धिवर्णम् आश्रयते, अत्र वृद्धिवर्णः एव नास्ति आद्यः। अतः कथम् अत्र वृद्धसंज्ञा स्यात्? वृद्धसंज्ञा एव यदि नास्ति तर्हि अदन्तबाह्वादिभिन्नप्रकृतिकः यः उपगु इति शब्दः वर्तते तस्य तस्मात् छ प्रत्ययस्य प्राप्तिरेव नास्ति। तर्हि कथं तत्र तस्य बाधनाय तस्यापत्यम् इति सूत्रम् इत्युच्यते? किं पृथक् सूत्रेण? तर्हि पृथक् सूत्रस्य अस्य प्रयोजनं किम् इत्यतः आह। तर्हि प्रयोजनम् इतोपि स्पष्टीकुर्वन् कथयन् अस्ति मूले वार्तिकस्य चतुर्थे चरणे। किं? वृद्धान्यस्य प्रयोजनं। वृद्धानि
अस्य प्रयोजनं वर्तन्ते। नाम वृद्धसंज्ञकानि यानि शब्दस्वरूपाणि वर्तन्ते तानि शब्दस्वरूपाणि अस्य सूत्रस्य प्रयोजनं भवन्ति इति। नाम तस्यापत्यम् इत्यस्य प्रयोजनं भवन्ति इति। समीचीनम्। उदाहरणाय तत्र प्रतिपाद्यते। किं प्रतिपाद्यते पश्यन्तु। भानोरपत्यं भानवः इत्यादौ यानि भान्वादिप्रातिपदिकानि वृद्धानि, समीचीनं, भानुशब्दः वर्तते, तस्य आद्यः यः स्वरः वर्तते सः वृद्धसंज्ञकः अस्ति खलु। भकारोत्तरवर्ती आकारः क्षन्तव्यः। वृद्धिसंज्ञकः अस्ति खलु। अतः वृद्धिर्यस्य चामादिस्तद्वृद्धम् इत्यनेन भानुशब्दस्य वृद्धसंज्ञा भवत्येव। समीचीनम्। अपि च अग्रे कथयति यानि उपग्वादिप्रातिपदिकानि नामधेयत्वात् वृद्धानि। अग्रे एकं वार्तिकं पठिष्यते। वा नामधेयस्य, नाम नामधेयस्यापि, नाम तत्र अभिधानशब्दः यः वर्तते, कस्यचित् संज्ञा अथवा कस्यचित् अभिधानं यद्भवति, नाम यस्य भवति, तद् नामवाचकं शब्दस्वरूपम् अपि विकल्पेन वृद्धसंज्ञकं भवति इत्यपि एकं वार्तिकम् अग्रे पठिष्यते। अतः उपगु इति शब्दः अपि विकल्पेन वृद्धसंज्ञकः भवितुम् अर्हति यदि नामधेयत्वं तस्य वर्तते तर्हि। तदेव कथयति यानि उपग्वादिप्रातिपदिकानि नामधेयत्वात् वृद्धानि। नामधेयत्वं यदि तेषाम् उपगु इत्यादीनां शब्दानां विवक्षितं तेपि एकस्मिन् पक्षे विकल्पेन वृद्धसंज्ञां भजन्ते। कथयति तेभ्यः नाम भानु इत्यादिभ्यः शब्देभ्यः उपगु इत्यादयश्च शब्दाः नामधेयत्वेन विवक्षिताः यदि तादृशाः तेभ्यः, तर्हि तेभ्यः तेषां तु वृद्धसंज्ञा भवत्येव खलु। अतः तत्र कथयति किं, तेभ्यः छप् प्रत्ययबाधनार्थं, नाम छप् प्रत्ययस्य बाधनाय तस्यापत्यम् इति पृथक् सूत्रम् इत्यर्थः। नाम तस्यापत्यमिति पृथक् सूत्रं कर्तव्यमेव इति तत्र अर्थः भवति इति। एवं खलु। तत्र तस्येदम् इत्यस्य बाधकः छप् प्रत्ययः। यथा तस्येदम् इत्यत्र इदम् इत्यनेन अपत्यार्थोऽपि गृहीतुं शक्यते इत्युक्तमेव, परन्तु छप् प्रत्ययः नापेक्षितः अपत्यार्थे, अतः तस्यापि बाधनाय प्रकृते तस्यापत्यमिति पृथक् सूत्रं कर्तव्यमेव। विशेषेण प्रयोजनं तु वृद्धसंज्ञकेभ्यः भवति इति। समीचीनं। यथा भानु इति शब्दः यथा वर्तते, अथवा नामधेयत्वात् उपगु इति यः शब्दः वर्तते, सः न तु अदन्तः वर्तते न च बाह्वादिप्रकृतिकः वर्तते इति तत्र अवधानं कर्तव्यं। समीचीनम्। अग्रे कश्चन विचारः व्याख्यात्र अत्र उच्यमानः वर्तते। यद्यपि एतावता श्लोकवार्तिकगतः विचारः सम्पन्नः, परन्तु विशिष्टः कश्चन विचारः अत्र उच्यमानः वर्तते। किं कथयति, ननु तस्येदम् इत्यणि अदन्तत्वेन बोधः। एवं खलु। क्षन्तव्यः। इदन्त्वेन बोधः, अदन्तत्वेन इति न, इदन्त्वेन। इदमः भावः इदन्त्वं। समीचीनम्। इदं शब्दात् त्व इति प्रत्ययः यदि क्रियेत तर्हि इदन्त्वम् इति आयाति। अतः किमित्युच्यते, ननु तस्येदम् इत्यणि इदन्त्वेन बोधः। नाम तत्र विद्यमानः यः तस्येदम् इत्यनेन यः अण् विधीयते तस्मिन् अणि सति नाम तस्य इदम् अथवा तस्य अयं तस्य इयम् इति तत्र सामान्येन इदमिति शब्दप्रयोगः कृतः वर्तते, तेन इदन्त्वेन बोधः भवति इति अग्रे उच्यते। तस्यापत्यम् इत्यणि तु अपत्यत्वेन बोधः, तत्र अपत्यत्वेन बोधः भवति इति शाब्दबोधे वैलक्षण्यसत्वात्। शाब्दबोधे वैलक्षण्यं वर्तते खलु। तस्य इदं तस्य अपत्यम् इति उभयत्र एव प्रयुक्ताभ्याम् इदम् अपत्यम् इति आभ्यां शब्दाभ्याम् अथवा पदाभ्यां शाब्दबोधे किञ्चन वैलक्षण्यम् अस्ति एव खलु। एवं खलु। वैलक्षण्यसत्वात् तस्येदम् इत्यपत्येपि
इति श्लोकवार्तिकम् आरब्धं खलु, तस्येदमित्यपत्येपि इत्याक्षेपः एव अयम् अनुपपन्नः, नाम एषः आक्षेपः एव न युज्यते खलु। नाम तस्येदम् इत्यनेन, तत्र इदम् इत्यनेन अपत्यार्थः गृहीतुं न शक्यते। अनुपपन्नः इति चेत् न, तथा न भवता शङ्कनीयम्। तस्येदम् इत्यत्र विद्यमानेन इदम् इत्यनेन अपत्यार्थोऽपि गृहीतुं शक्यते। कुतः तद् अग्रे उच्यते, एतद्वार्तिकभाष्यप्रामाण्येन। इदं वार्तिकं किं, तस्येदमित्यपत्ये विबाधनार्थं कृतं ब्रुवेत्, उत्सर्गशेष एवासौ वृद्धान्यस्य प्रयोजनम् इति यद्वार्तिकं वर्तते, तद्वार्तिकस्य भाष्यस्य प्रामाण्येन तस्येदम् इति इदं शब्देन अपत्यस्य इदन्त्वेन ग्रहणाभावविज्ञानात् इति। वस्तुतः ग्रहणाभावविज्ञानम् इत्युच्यते, ग्रहणभावविज्ञानम् इति वक्तव्यम्, एवं खलु। यतः तस्येदम् इत्यस्य एव तस्येदम् इत्यस्य अपवादः छप्रत्ययः, एवं वा न वा। तस्येदम् इत्यस्य अपवादः छप्रत्ययः, छप्रत्ययस्य बाधनाय तस्यापत्यमिति सूत्रं, वा न वा। तर्हि छप्रत्ययेन सह सम्बन्धः यदि स्थापनीयः तस्यापत्यम् इत्यस्य, तर्हि तस्येदम् इत्यनेन अपत्यार्थः सम्भवत्येव इत्येव खलु अस्माभिः तत्र प्रतिपादनीयम्। अतः व्याख्यात्रा अन्ते यद् अत्र आगत्य उक्तं वर्तते, किम्, इदं शब्देन अपत्यस्य इदन्त्वेन विज्ञानात्, तस्येदमिति इदं शब्देन अपत्यस्य इदन्त्वेन, अपत्यं यद् वर्तते तस्य इदन्त्वेन ग्रहणाभावविज्ञानात्, नाम इदन्त्वेन तस्य ग्रहणं न सम्भवति इति, एवं किल। अतः अत्र ग्रहण अभावविज्ञानम् इति न वक्तव्यं, ग्रहणभावविज्ञानम् इति वक्तव्यं। ग्रहणभावविज्ञानात् अथवा ग्रहणविज्ञानात् इति वा वक्तव्यम् इति मम भाति। अतः एव सर्वोऽपि यः सिद्धान्तः एतावता विचारितः अस्माभिः तस्य सङ्गतिः भवति खलु। यदा इदन्त्वेन यदा अपत्यार्थोऽपि गृहीतः भवति, समीचीनं। कीदृशः अपत्यार्थः, अदन्तबाह्वादिप्रकृतिभिन्नः अपत्यार्थः इति। ततः परमेव तस्य अपवादः तत्र छः उपस्थितः भवति, तस्य च छस्य बाधनाय तस्यापत्यमिति पृथक् सूत्रं कर्तव्यम्, एवं खलु। अतः अत्र किञ्चित् ग्रहणभावविज्ञानात् इति वक्तव्यम् इति अत्र पाठभेदस्तु द्रष्टव्यः सकृत्। तथापि ग्रहण अभावविज्ञानात् इति यदुक्तं तत्र सङ्गतिः कथम् इति चिन्तनीयं। सङ्गतिः मम तु सङ्गतिः इत्थं भाति, ग्रहणभावविज्ञानात् एवं रीत्या सङ्गतिः कर्तव्या, अथवा ग्रहणविज्ञानात् इति वा सङ्गतिः तत्र कर्तव्या, एवं किल। अथवा ग्रहणाभावविज्ञानात् इत्यत्र भवन्तः श्रोतारः काञ्चित् सङ्गतिं यदि पश्यन्ति, अवश्यं प्रकारान्तरेण मामपि पश्चात् बोधयितुं शक्नुवन्ति। सद्यः अत्र ग्रहण अभावविज्ञानविषये तत्र अहं किञ्चित् सिद्धान्तविरोधं पश्यन्नस्मि, अवगच्छन्नस्मि। कदाचित् मम अवगमने न्यूनता भवितुम् अर्हति, अथवा अत्र विशेषः अस्ति समन्वयने यदि, तर्हि भवद्भिः निश्चयेन अहं सूचनीयः भवतु। यद्यपि मुख्यः विचारः तु पूर्वं समाप्तः एव, तथापि भाष्यकारेण अतिरिक्ततया कश्चन पक्षः उद्भावितः, तस्य च समाधानमत्र कृतं। तत्रापि अस्माभिः सङ्गतिः अस्ति वा न वा इति सम्यक्तया विचारणीयम् एव। एतावदुक्त्वा अग्रे किमुक्तवान्, प्रदीयतां दाशरथाय मैथिली इति तु आर्षत्वान् न दुष्यति इत्यास्तां तावत्। दाशरथये इति खलु वक्तव्यं। दशरथस्य अपत्यम् इत्यस्मिन् अर्थे अदन्तात् इञ प्रत्ययः खलु विधातव्यः खलु। अत इञ इत्यनेन अदन्तात् इञ प्रत्ययः खलु विधातव्यः, एवं खलु।
विशेष अण अण अण्य इत्यादि प्रत्ययानां विशेषविधानाभावात् अतः इति अदन्तात् इञ प्रत्ययः सति दशरथस्य अपत्यं पुमान् दाशरथिः इति यथा प्रसिद्धः प्रयोगः अस्माभिः श्रूयते एव, तद्वत् अत्रापि प्रदीयतां दाशरथये यद्यपि छन्दोभङ्गादिकं सर्वं स्यात्, परन्तु प्रकारान्तरेण छन्दसः मर्यादा रक्षणीया श्लोककर्त्रा, तथापि एवं रीत्या श्लोकः श्रूयते। अतः तत्र दाशरथः इति अकारान्तः अपि प्रयुक्तः प्रयोगः। अतः अस्य प्रयोगस्य तु आर्षत्वादेव तत्र साधुत्वं कथनीयम् इति। यतः आर्षप्रयोगाः यथा वर्तन्ते ते तथैव स्वीकर्तव्याः। तत्र पाणिनेः प्रचोदरादीनि यथोपदिष्टम् इत्यपि तत्र प्रयोजनं भवति, परन्तु येन एषः प्रयोगः कृतः तस्य आर्षत्वमपि भवेत्, शिष्टत्वं भवेत्, शिष्टचेष्टितत्वम् अस्य प्रयोगस्य भवेत्। अतः अयं प्रयोगः साधयितुं शक्यते इति व्याख्याता कथयति। यद्यपि पाणिनीयः प्रयोगः अथवा शिष्टसम्मतः प्रयोगस्तु दाशरथिः इत्येव भवति, चतुर्थ्याञ्च दाशरथये इत्येव तत्र प्रयोक्तव्यम् इत्यर्थः। भवतु नाम मूले अग्रे किं कथयति व्याख्याता, कृतसन्धेः किमिति। तत्र मूले अस्तु, मूले ततः अपि पूर्वं किमपि उक्तं, योगविभागस्तु भानोरपत्यं भानवः। कस्य योगविभागस्य विषये इदमुच्यते नाम, पूर्वपक्षिणा यद् आक्षिप्तमासीत्, किं तस्यापत्यमत इञ इत्येव एकं सूत्रं भवितुमर्हति खलु। तथा न भोः, अत्र तस्यापत्यम् इति पृथक् एकं सूत्रं कर्तव्यम्, अत इञ इति इत्यादीनि पृथक् सूत्राणि वक्तव्यानि इति। नाम योगविभागं विधाय एव, योगविभागः नाम सूत्रद्वयं कृत्वैव अत्र सूत्रं वक्तव्यं। किमर्थं वक्तव्यं, तस्य तु प्रयोजनानि दृष्टानि एव। योगविभागस्तु भानोरपत्यं भानवः, एतदनन्तरं पूर्णविरामः अपि स्थापनीयः मूले, तेन स्पष्टता भवति। भवतां पुस्तके स्यात् यदि, तर्हि वरं, मम पुस्तके नास्ति इति कृत्वा स्थापितवान्। समीचीनम्। एवञ्च एतावान् विचारः तत्र श्लोकवार्तिकमादाय कृतः। इदानीम् अत्र समर्थानां प्रथमाद्वा इति खलु सूत्रम् अस्माभिः पठितं। तत्र तस्य सूत्रस्य इतोपि उदाहरणानि दीयमानानि वर्तन्ते ग्रन्थकारेण। यद्यपि तत्र तत्तद्विषये उक्तमेव, परन्तु नाम अस्माभिरपि भवतां पुरतः उपस्थापितमेव, परन्तु ते विषयाः अधुना मूलग्रन्थकर्त्रा अधुना ते विषयाः उच्यमानाः वर्तन्ते। तत्र पृच्छति, किं कृतसन्धेः किम् इति। मूले उक्तं खलु, कृतसन्धेः किं सौत्थितिः। एषः विचारः अस्माभिः विस्तरेण पूर्वं विचारितः अस्ति। व्याख्यातारम् अनुसरन्तु। समर्थानां प्रथमाद्वा इति अधिकारसूत्रस्थसमर्थग्रहणलब्धं कृतसन्धेः इत्येतत् किमर्थम् इति प्रश्नः। एवं खलु, तत्र अस्माभिः दृष्टं यत् सामर्थ्यं नाम परिनिष्ठितत्वं नाम कृतसन्धिकार्यम् इति खलु पठितम्। अतः तस्य प्रयोजनं तत्रैव यद्यपि स्पष्टीकृतं, नाम प्रयोजनं किं, तत् प्रयोजनम् इदानीम् उच्यमानं वर्तते। अतः किं कथयति व्याख्याता, कृतसन्धेः इत्येतत् किमर्थम् इति प्रश्नः। तस्य उत्तरं दत्तमेव, सौत्थितिः। पश्यन्तु अग्रे, सु अर्थात् शोभनः, उत्थितः सूत्थितः, शोभना उत्थितः सूत्थितः, शोभनार्थे सु इति अत्र शब्दस्वरूपं गृह्यते। कथयति, प्रादिसमासे केन
कुगतिप्रादयः इत्यनेन प्रादिसमासे सवर्णदीर्घः नाम सवर्णदीर्घो भवति। ततः अग्रे उच्यते सूत्थितस्य अपत्यं सौत्थितिः। नाम प्रादिसमासे सति आदौ सवर्णदीर्घः भवति, नाम सु उत्थित अनयोः अकः सवर्णदीर्घः इत्यनेन सवर्णदीर्घविधानं भवति। ततः परं सूत्थितस्य अपत्यं सौत्थितिः इति रूपं साध्यते। एवं खलु। नाम सौत्थित इति शब्दात् अत इञ इत्यनेन इञ प्रत्ययः क्रियते। तदेव अग्रे कथयन् अस्ति। अत इञ सुब्लुक् नाम तदेव सूत्थितस्य अपत्यमिति लौकिकविग्रहः खलु। अलौकिकविग्रहः कथं सूत्थित ङस् इति, तदनन्तरम् इञ प्रत्ययः सूत्थित ङस् इञ, तदनन्तरं कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा सुबोधातुप्रातिपदिकयोः इत्यनेन सुब्लुक्। एवं किल। सूत्थित इ आदिवृद्धिः, सौत्थित इ यस्येति च इत्यनेन अकारलोपः, नाम तकारोत्तरवर्ती यः अकारः तस्य लोपः। सौत्थित इ एवं खलु। मेलनेन सौत्थितिः इति रूपं सिद्धं भवति। समीचीनम्। अग्रे कथयति कृतसन्धेः इत्यभावे तु सु उत्थित इत्यस्यामेव दशायाम् एवं खलु। नाम सन्धिं न कुर्मः, सन्धेः पूर्वमेव कथयति सवर्णदीर्घात् परत्वात् आदिवृद्धौ। नाम सवर्णदीर्घः अष्टाध्याय्यां पूर्वं वर्तते, आदिवृद्धिः परतः वर्तते। अतः परत्वात् आदिवृद्धिः नाम परत्वात् आदिवृद्धिः आदौ प्रवर्तेत। किं कथयति सवर्णदीर्घात् परत्वात् आदिवृद्धौ नाम सवर्णदीर्घं प्रबाध्य अत्र आदिवृद्धिः प्रवर्तेत। तर्हि कथयति आदिवृद्धौ कृतायाम् आवादेशे नाम आदिवृद्धिः यदि कृता तर्हि का स्थितिः सौ उत्थित इ सौ उत्थित इति आवादेशे सौ उत्थिति नाम इञ अपि अस्ति तत्र सौ उत्थितिः इति स्यात् इति अनिष्टः प्रयोगः स्यात् इति भावः इति अर्थः। समीचीनं। तन्मा भूत् एतदर्थं परिनिष्ठितत्वं शब्दस्य अपेक्षितं। परिनिष्ठितत्वं नाम कृतसन्धिकार्यत्वम् इत्यर्थः। ततः परमेव तत्र तद्धितप्रत्ययः सुबन्तात् विधातुं शक्यः, अन्यथा न। समीचीनम्। अग्रे कश्चन अत्र विचारः, मूले यः विचारः उक्तः वर्तते अग्रे, तस्य विचारस्य अवतरणिकात्वेन अग्रे कथयन् अस्ति। किं कथयति तत् पश्यन्तु। ननु अन्तरङ्गत्वात् सवर्णदीर्घे कृते तदुत्तरमेव इञप्रत्ययः उचितः वा न वा। नाम सवर्णदीर्घः यः वर्तते सः अन्तरङ्गः। अतः अन्तरङ्गशास्त्रस्य आदौ प्रवृत्तिः कर्तव्या एवं खलु। तदेव उच्यते किल अन्तरङ्गत्वात् सवर्णदीर्घे कृते आदौ सवर्णदीर्घः भवतु। असिद्धं बहिरङ्गमन्तरङ्गे अथवा नैव तदेव नित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इत्यपि भवितुमर्हति खलु। परत्वात् आदिवृद्धिः भवति इति खलु पूर्वमुक्तं। परन्तु परापेक्षया अपि अन्तरङ्गस्य खलु बलीयस्त्वं भवति एवं खलु। अतः अन्तरङ्गत्वात् सवर्णदीर्घे कृते नाम अन्तरङ्गत्वात् आदौ अत्र नाम परापेक्षया अन्तरङ्गत्वं वर्तते कस्य सवर्णदीर्घस्य इत्यस्य। अन्तरङ्गञ्च किं भवति बहिरङ्गञ्च किं भवति इति अस्माभिः असकृत् पूर्वप्रकरणेषु पठितं वर्तते। अतः सवर्णदीर्घः अत्र अन्तरङ्गभूतः इति कृत्वा तस्य आदौ प्रवृत्तिः भवति, तदुत्तरमेव तत्र इञप्रत्ययः उचितः एवं खलु। आदौ सवर्णदीर्घः तदनन्तरं तत्र तद्धितप्रत्ययम् इञ इति प्रत्ययं कुर्मः।
समीचीनं। कथयति परात् अन्तरङ्गस्य बलवत्वात् इत्युक्तमेव खलु। नाम शास्त्रापेक्षया अन्तरङ्गशास्त्रस्य बलवत्वं भवति इति। एवं किल। कथयति ततश्च सन्धेः प्राक्, नाम सन्धिकार्यात् पूर्वमेव तद्धितोत्पत्तेः अप्रसक्तेः, नाम तद्धितस्य उत्पत्तिः सन्धेः प्राक् भवितुम् एव नार्हति। कुतः? सवर्णदीर्घाख्यस्य सन्धिकार्यस्य अन्तरङ्गत्वात्। सन्धेः प्राक् तद्धितोत्पत्तेः अप्रसक्तेः कृतसन्धेः इति व्यर्थमेव। तर्हि कृसन्धेः इति व्यर्थं खलु, वा न वा? कृसन्धिकार्यस्य इति यदुच्यते तद् व्यर्थमेव खलु। तस्य किं प्रयोजनं? यदि अन्तरङ्गत्वात् आदौ एव तत्र नाम तद्धितोत्पत्तेः पूर्वमेव, एवं किल, अथवा तद्धितोत्पत्तिम् आश्रित्य तत्र उत्थित इत्यवस्थायाम् आदौ एव आदिवृद्धौ प्राप्तायां तत्र ततः अपि पूर्वं सन्धिकार्यं प्रवर्तते खलु। अतः तत्सन्धिकार्यात् कार्यं वक्तुं समर्थानां प्रथमाद्वा इत्यत्र समर्थग्रहणं कर्तव्यम् इति नास्ति खलु। तद्व्यर्थं खलु, अन्तरङ्गत्वादेव सिद्ध्यति खलु, वा न वा? अन्तरङ्गत्वादेव तत्र सन्धिकार्यम् आदौ प्रवर्तते, पश्चात् तत्र तद्धितोत्पत्तिः, एवं खलु। तर्हि कृतसन्धिकार्यम् इति यद्वचनं तद्व्यर्थं खलु इत्यतः आह। अतः तत्र कथयति एतादृश जिज्ञासायां जातायां मूले उच्यते किम्? अकृतेति। मूले उक्तम् अकृतव्यूहपरिभाषया सावुत्थितिर्मा भूत् इति। तत्र अकृतव्यूह इति परिभाषायाः आश्रयणं स्वीक्रियते। अकृतव्यूहाः पाणिनीयाः निमित्तं विनाशोन्मुखं दृष्ट्वा तत्कार्यं न कुर्वन्ति इति अर्थः इति अस्माभिः परिभाषाप्रकरणस्य सर्वान्ते एषा परिभाषा पठिता। समीचीनं। तदुत्तरं विविधैः प्रमाणैः युक्तिभिश्च शब्दाधिकारे एषा परिभाषा, अस्याः परिभाषायाः खण्डनमपि अस्माभिः दृष्टमेव। समीचीनम्। अतः परन्तु दीक्षितस्तु एतां परिभाषाम् अङ्गीकरोति, एतां परिभाषाञ्चादाय विविधाः व्यवस्थाः कथयति। अतः अस्माभिः आदौ अत्र दीक्षितं मतमादाय अवगन्तव्यं। तदनन्तरं यदि किमपि खण्डनं प्रत्याख्यानादिकं भवति तदस्माभिः साधनीयं। समीचीनम्। अग्रे कथयति अन्तरङ्गपरिभाषायाः अपि अपवादभूतया अकृतव्यूहपरिभाषया सन्धेः प्रागेव प्रत्ययः स्यात् इति। नाम अन्तरङ्गपरिभाषा या वर्तते खलु, परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति, तस्याः अपि अपवादभूता परिभाषा का? अकृतव्यूहाः पाणिनीयाः इति, एवं खलु। अतः तया परिभाषया सन्धेः प्रागेव प्रत्ययः स्यात्। नाम अत्र सन्धिकार्यं यद्वर्तते, किं सवर्णदीर्घसन्धिकार्यं यद्वर्तते, तस्मात् प्रागेव अत्र प्रत्ययस्य उत्पत्तिः स्यात्। कस्य प्रत्ययस्य? तद्धितप्रत्ययस्य। एवं किल। अग्रे कथयति ततश्च आदिवृद्ध्यपेक्षया अन्तरङ्गोऽपि सवर्णदीर्घः अकृतव्यूहपरिभाषया, एवं खलु। आदिवृद्ध्यपेक्षया सवर्णदीर्घः अन्तरङ्गः अस्ति इति अस्माभिः पूर्वमुक्तम् एव खलु, एवं खलु। आदिवृद्ध्यपेक्षया अन्तरङ्गोऽपि सवर्णदीर्घः अकृतव्यूहपरिभाषया आदिवृद्धेः प्राङ् न प्रवर्तते। अकृतव्यूहपरिभाषा अत्र अपवादपरिभाषा भवति।
अन्तरङ्गपरिभाषायाः। अतः तस्याः परिभाषायाः उपस्थित्या तत्र सवर्णदीर्घः यः वर्तते सः सवर्णदीर्घः आदिवृद्धेः पूर्वं न प्रवर्तते। आदिवृद्धेः पूर्वं यदि तस्य प्रवृत्तिः न स्यात् तर्हि तु आदिवृद्धिः आदौ स्यात्। आदिवृद्धिः यदि स्यात् तर्हि तु पश्चात् अकः सवर्णदीर्घः इत्यस्य अवसरः एव न स्यात् खलु, वा न वा? यतः आदिवृद्धौ सत्यां तु सु इत्यत्र विद्यमानस्य उ इत्यस्य औ इति भविष्यति। औ इति यदि भविष्यति तर्हि ततः परतः तस्य सवर्णी उ इति न स्यात्। उत्थितः इत्यस्य उ इति तस्य सवर्णी नास्ति एव। अतः पश्चात् तु सवर्णदीर्घप्रसङ्गः एव न तिष्ठेत इति उच्यमानम् अस्ति। कथयति एवञ्च सवर्णदीर्घात् प्रागेव आदिवृद्धौ आवादेशे सावुत्थितिः इति स्यादित्यर्थः। नाम सवर्णदीर्घात् प्रागेव इमाः सर्वाः अपि अव्यवस्थाः अत्र उत्पन्नाः स्युः इति अर्थः वर्तते। समीचीनम्। अतः प्रकृते कृतसन्धिकार्यत्वम् इति अपेक्षितम् एव। नाम समर्थानां प्रथमाद्वा इत्यत्र समर्थानाम् इत्यपेक्षितमेव इत्युच्यते। अग्रे कथयति न च ई सति, नाम इय इति प्रत्यये सति कृते सवर्णदीर्घे, नाम इय प्रत्यये सति सवर्णदीर्घः क्रियते उकारस्य जायमानया वृद्ध्या सवर्णदीर्घनिमित्तस्य कस्यचित् विनाशाभावात् अकृतव्यूहपरिभाषायाः कथमिह प्रवृत्तिरिति वाच्यं खलु। यथा अकृतव्यूहपरिभाषा कदा प्रवर्तते? किमुच्यते तत्र? निमित्तं विनाशोन्मुखं दृष्ट्वा तत्कार्यं न प्रवर्तते इत्यर्थः खलु। तर्हि अत्र कश्चन मुखरूपं निमित्तमेव किमपि न लभ्यते। कदा न लभ्यते तदत्र द्रष्टव्यं। किं न च ई सति, नाम ई प्रत्यये सति कृते सवर्णदीर्घे, नाम आदौ ई प्रत्ययं कुर्मः ततः सवर्णदीर्घं कुर्मः ऊकारस्य जायमानया वृद्ध्या, नाम तत्र विद्यमानः यः ऊकारः सवर्णदीर्घानन्तरं यः लभ्यते ऊकारः तस्य वृद्ध्या एवं खलु। अपि च ई सति इति उच्यते, नाम ई प्रत्यये सति इति। तर्हि किमुच्यते? ऊकारस्य जायमानया वृद्ध्या सवर्णदीर्घनिमित्तस्य कस्यचित् विनाशाभावात्, नाम सवर्णदीर्घनिमित्तः कश्चन तत्र सवर्णदीर्घनिमित्तं तत्र यः कोऽपि तत्र, नाम सवर्णदीर्घनिमित्तः तत्र कश्चन तत्र विनाशः एव न उत्पद्यते, नाम अनिष्टता या कापि न उत्पद्यते इति भावः। सवर्णदीर्घः भविष्यति, तदनन्तरं तु ततः परं तत्र वृद्धिः अस्माभिः करिष्यते एव। कश्चन विनाशः, काचित् अनिष्टता तत्र न जायमाना वर्तते। कथयति कस्यचित् विनाशाभावात् अकृतव्यूहपरिभाषायाः कथमिह प्रवृत्तिः, न विनाशोन्मुखं निमित्तं विनाशोन्मुखं दृष्ट्वा तत्कार्यं न कुर्वन्ति इति खलु उच्यते अकृतव्यूहाः पाणिनीयाः इत्यनया परिभाषया, यच्च अस्माभिः तत्र परिभाषाप्रकरणस्य अन्ते पठितम् एवं खलु। अतः अत्र काचित् विनाशोन्मुखतैव नास्ति। अतः कुतः अस्याः परिभाषायाः अत्र प्रवृत्तिः इति न वक्तव्यं। तत्र कुतः न वक्तव्यं तद् कथयति। यदि सवर्णदीर्घो न स्यात् तदा सु उत्थित इत्यवस्थायां सकारात् उकारस्य वृद्ध्या औकारे सति, तत्र सवर्णदीर्घः यदि न स्यात् तर्हि सु उत्थितः इति या अवस्था वर्तते तत्र सकारात् यः उकारः वर्तते तस्य उकारस्य वृद्ध्या, नाम वृद्धिद्वारा औकारे सति सवर्णदीर्घनिमित्तस्य अकः विनाशः स्यात् एवं खलु। सवर्णदीर्घः यदि न स्यात् तर्हि सु इत्यत्र विद्यमानः यः औकारः एवं खलु, नाम सु इत्यत्र विद्यमानः यः उकारः तस्य औकारत्वेन परिवर्तनं भविष्यत्येव खलु। केन? आदिवृद्ध्या।
अतः सवर्णदीर्घनिमित्तः यः अक् तस्य विनाशः खलु भवति। यतः अकः सवर्णे दीर्घः इति खलु उच्यते। अत्र अक् कः वर्तते? सकारोत्तरवर्ती उकारः। सः औ इति रूपेण यदि प्रवृत्तः तर्हि तु तस्य विनाशः जातः एव खलु। अकः विनाशः भविष्यत्येव खलु। अकः विनाशः यदि जातः तर्हि कथं सवर्णदीर्घः भविष्यति? अतः विनाशोऽपि अत्र जायमानः एव वर्तते। अतः निमित्तं विनाशोन्मुखं दृष्ट्वा तत्कार्यं न कुर्वन्ति इति अत्र अकृतव्यूहपरिभाषायाः प्रवृत्तिः अस्ति एव इति उच्यते। कथयति अकः विनाशः स्यात् इति सम्भावनया अकृतव्यूहपरिभाषायाः प्रवृत्तेः इति कथञ्चित् योज्यं, नाम कथञ्चित् अत्र अकृतव्यूहपरिभाषायाः तत्र प्रवृत्तिः प्रदर्शनीया। कथञ्चित् कथञ्चित् नाम कथञ्चित् अत्र द्राविडप्राणायामं कृत्वा तस्याः परिभाषायाः कथञ्चित् अत्र प्रवृत्तिः कर्तव्या इति दीक्षितस्य किञ्चित् समर्थनं कृत्वा एतावत् उक्तवान् एषः। वस्तुतः अयं तु अकृतव्यूहपरिभाषा पक्षधरः नास्ति। कुतः? यतः नागेशम् अनुसरति प्राधान्येन अयं व्याख्याता। सा च परिभाषा नागेशेन खण्डिता, भाष्यविरुद्धा, निष्फला च वर्तते इति तत्र अस्माभिः पठितमेव। अग्रे नाम अस्याः परिभाषायाः विना अपि अत्र सङ्गतिः भवितुम् अर्हति इत्यस्मिन् विषये अग्रे कथयन् अस्ति। किं? वस्तुतस्तु इत्यतः किं कथयति? वस्तुतस्तु अकृतव्यूहपरिभाषा नास्त्येव तदेव। नाम अस्याः परिभाषायाः यत्किमपि अस्तित्वमेव नास्ति भोः। कुतः कथयति? भाष्ये क्वापि अव्यवहृतत्वात्। भाष्ये एषा परिभाषा न व्यवहृता। अग्रे कथयति प्रत्युत भाष्यविरुद्धत्वाच्च। भाष्ये अस्याः परिभाषायाः व्यवहारः नास्ति इत्येकम्। इदं वचनं दीक्षितस्य एव भवति। अकृतव्यूहाः पाणिनीयाः। प्रत्युत भाष्यविरुद्धत्वाच्च। प्रत्युत भाष्ये विरोधः वर्तते। भाष्ये इदं नोक्तं, तद् भाष्ये कथञ्च विरोधः वर्तते तत्सर्वम् अस्माभिः शब्दाधिकारप्रकरणे प्रतिपादितमेव अस्ति। समीचीनं। तर्हि कथं सङ्गतिः अत्र? यः पक्षः उत्थापितः आसीत्, नाम अन्तरङ्गत्वात् आदौ एव तत्र सवर्णदीर्घः भवति। अतः सवर्णदीर्घं वक्तुम् अत्र कृतसन्धिकार्यत्वम् इति वक्तव्यम् इत्यत्र कथं सङ्गतिः खलु? तदर्थम् अग्रे कथयति। किं कथयति पश्यन्तु। विप्रतिषेधे परं कार्यम् इति सूत्रभाष्यैः परात् अन्तरङ्गं बलीयः इत्युक्त्वा सौत्थितिः इत्यत्र पराम् अपि आदिवृद्धिं बाधित्वा अन्तरङ्गः एकादेशः इत्युक्तम्। समीचीनं। अन्तरङ्गः एकादेशः प्रवर्तते इति तत्र उक्तम्। अस्तु। पदस्य विभज्य अन्वाख्याने तु सु उत्थित इति स्थिते परत्वात् वृद्धिः प्राप्ता अन्तरङ्गत्वात् एकादेशः इति कैयटः। नाम प्रकृते भाष्ये तु तत्र परत्वात् वृद्धिः प्राप्ता भवति, अन्तरङ्गत्वात् एकादेशः एव भवति इत्येव उक्तम्। एवं खलु? किमुक्तं पश्यन्तु, पुनः पङ्क्तिं पठन्तु। प्रतिषेधे परं कार्यम् इति सूत्रभाष्यैः परात् अन्तरङ्गं बलीयः इत्युक्त्वा सौत्थिति इत्यत्र पराम् अपि आदिवृद्धिं बाधित्वा अन्तरङ्गः एकादेशः प्रवर्तते। नाम आदौ तत्र सन्धिकार्यमेव भवति खलु? अग्रे किं? पदस्य विभज्य अन्वाख्याने तु, नाम सु उत्थित इति एवं रीत्या पृथक् पदद्वयं यदि स्वीकृतं भवति तादृश अन्वाख्याने तु सु उत्थित इति स्थिते परत्वात् वृद्धिः प्राप्तः अन्तरङ्गत्वात् एकादेशः भवति इति कैयटेन उच्यते। समीचीनं। तर्हि तदेव समर्थानां प्रथमाद्वा इत्यत्र सामर्थ्यग्रहणं किमर्थम् इत्येतत् तस्य अन्येषु प्रयोगेषु अन्यत्र चारितार्थ्यं भवितुम् अर्हति। सन्धिकार्यं किम्? एकं सवर्णदीर्घाख्यम् एव वा? अन्यानि अपि सन्धिकार्याणि भवितुम् अर्हन्ति। अतः अन्यत्र अपि अस्य सामर्थ्यस्य प्रयोजनं भवितुम् अर्हति। ते के प्रयोगाः ते तु द्रष्टव्याः। अपि च स्पष्टतार्थमपि भवितुम् अर्हति।
अतः भाष्ये यदि एवं रीत्या प्रकारान्तरेण नाम यः पक्षः उपरि उत्थापितः एव आसीत् नाम अन्तरङ्गत्वादेव सिद्ध्यति कुतः कृतसन्धेः इति चेत् तस्य अन्येषु उदाहरणेषु क्वचित् प्रयोजनं निश्चयेन अस्माभिः ज्ञातव्यं। समीचीनम् इति भाष्यप्रामाण्यपूर्वकं कैयटप्रामाण्यपूर्वकं च अन्तरङ्गत्वादेव अत्र सवर्णदीर्घः सिद्धः भवति इत्येव प्रतिपाद्यमानं वर्तते। केन? व्याख्यात्रा अग्रे कथयति अकृतव्यूहपरिभाषा सत्त्वे परिभाषा असत्त्वे नैव परिभाषा सत्त्वे इत्येव अस्ति। परिभाषा सत्त्वे नाम परिभाषायाः सत्त्वे तदसङ्गतिः स्पष्टैव नाम अकृतव्यूहपरिभाषा यदि अत्र स्वीक्रियेत तर्हि भाष्ये अन्तरङ्गत्वात् सवर्णदीर्घः आदौ भवति इति यः सिद्धान्तः प्रतिपादितः तर्हि तस्य सिद्धान्तस्य असङ्गतिः स्पष्टा एव भवति। भाष्यं तु वयम् असङ्गतं कर्तुं न शक्नुमः। दीक्षितः असङ्गतः भवतु नाम एवं खलु। अग्रे कथयति सेदुष इत्यादौ अकृतव्यूहपरिभाषाफलस्य अन्यथा सिद्धिस्तु तत्र तत्र प्रपञ्चिता एव इति आस्तां तावत्। सेदुष इति सेदिवस् इति शब्दनिरूपणावसरे तत्र प्रथमाविभक्तेः बहुवचने सेदुषः इति प्रयोगः यः साध्यते तत्र अस्याः परिभाषायाः यत् फलम् एतया परिभाषया यत् फलं स्वीक्रियमाणं भवति दीक्षितेन तस्याः तु अन्यथापि सिद्धिः तस्य फलस्य तु अन्यथापि सिद्धिः भवितुम् अर्हति। अतः तत्र तत्र एषः विषयः प्रपञ्चितः एव नाम एषा परिभाषा पूर्वं बहुधा अस्माभिः खण्डितः एव इति एतावता अस्य अलम् एतेन विचारेण आस्तां तावत्। अग्रे कथयति विस्तरस्तु शब्देन्दुशेखरे ज्ञेयः नाम अस्मिन् विषये विस्तरः यदि अस्माभिः कर्तव्यः तर्हि सः शब्देन्दुशेखरे इतोपि अस्माभिः ज्ञातव्यः। अत एव शब्देन्दुशेखरे तत्र परिनिष्ठितत्वस्य इतोपि लक्षणं तत्र विशेषेण उक्तं वर्तते। तस्य अन्यानि अपि प्रयोजनानि तत्र उक्तानि वर्तन्ते। तानि च प्रयोजनानि अस्माभिः कालानन्तरम् अथवा उद्ग्रन्थे इतोपि सूक्ष्मतया द्रष्टुं शक्यन्ते इत्यर्थः। समीचीनम्। अग्रे प्रत्युदाहरणान्तरं चर्चयिष्यते तद्वयम् अग्रे द्रक्ष्यामः। अद्यतनपाठे तु तावत् एतावानेव विचारः करिष्यते। मुनित्रयं नमस्कृत्य क्लुप्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अपत्याधिकारप्रकरणस्य एषः अष्टमः पाठः सम्पन्नतां गतः। सर्वेभ्यः श्रोतृभ्यः नमः।